सर्वेभ्यो नमो नमः। दर्शनशास्त्रम् आश्रित्य प्रवर्तमानायाम् अस्यां कक्ष्यायां भवतां सर्वेषां स्वागतम्। अत्र भवन्तः पश्यन्तु, केचन बिन्दवः वर्तन्ते। सांख्यदर्शनस्य प्रवर्तकः, सांख्यम् इति पदस्य व्युत्पत्तिः, अर्थश्च, एवमेव सांख्यदर्शनस्य विशेषतः वा प्रतिपाद्य विषयाः। सांख्यदर्शने केषां केषां विषयाणां वर्णनं वर्तते, एतेषु सन्दर्भेषु वयम् इदानीं पठामः। तर्हि आगच्छन्तु। अत्र अस्यां सारण्यां भवन्तः पश्यन्तु, सांख्यदर्शनस्य प्रवर्तकः कः अस्ति? महर्षिः कपिलः। कस्य प्रवर्तकः? सांख्यदर्शनस्य प्रवर्तकः। तस्य कश्चन महान् ग्रन्थः वर्तते, सांख्यसूत्रम् इति। परन्तु एतत् सांख्यसूत्रम् इदानीं न उपलभ्यते। पुनश्च अत्र वयं पश्यामः, महर्षि कपिलः, तस्य शिष्यः वर्तते आसुरिः। आसुरेः शिष्यः पञ्चशिखः, एवमेव पञ्चशिखस्य शिष्यः ईश्वरकृष्णः। एते भवन्ति सांख्यदर्शनस्य प्रमुखाः आचार्याः। सांख्यकारिका इति ग्रन्थस्य नाम श्रुतं स्यात्। ईश्वरकृष्णस्य कृतिः, ईश्वरकृष्णस्य रचना सांख्यकारिका इदानीं प्रायः विश्वविद्यालयेषु संस्कृतक्षेत्रे छात्राः पठन्ति। सांख्यकारिका अयं ग्रन्थः इदानीम् उपलभ्यते। अस्य कर्ता कः? ईश्वरकृष्णः। पुनश्च सांख्यकारिकाम् आधारीकृत्य अनेके भाष्यकाराः भाष्यग्रन्थान् रचितवन्तः। तेषाम् अपि भाष्यग्रन्थानाम् अध्ययनं संस्कृतक्षेत्रे भवति। तर्हि आगच्छन्तु, अग्रे वयं जानीमः अस्य सांख्यदर्शनस्य विषये। पुनः वयम् अग्रे सरामः। सांख्यम् इति पदस्य व्युत्पत्तिः, अर्थश्च। भवन्तः पश्यन्तु, अत्र सांख्यम् इति पदस्य व्युत्पत्तिः कथं जायते, तस्य पदस्य कश्च अर्थः। तर्हि अत्र द्रष्टव्यं, संख्यायते अनया इति विग्रहात् सम् इत्युपसर्गपूर्वकं किं भवति? व्यक्तायां वाचि इत्यस्मात् चक्षधातोः अंगप्रत्यये पुनः स्त्रीत्व विवक्ष्यायां टाप् प्रत्यये कृते सति संख्या इति पदं निष्पद्यते। किं पदं निष्पद्यते? संख्या इति। अत्र पश्यन्तु, संख्या सम् उपसर्गः चक्षधातोः अंग प्रत्यये स्त्रियां टाप् इत्यत्र संख्यापदस्य निष्पत्तिः जायते। पुनश्च संख्या इति शब्दस्य सम्यक् विचारः इति अर्थः विचारार्थे स्वीक्रियते। तथैव चर्चा संख्या विचारणा इति अमरकोशः वदति। कुत्र उल्लिखितमस्ति? अमरकोशे। किं? चर्चा संख्या विचारणा इति। अतः संख्या इत्यस्मात् तस्येदम् इति सूत्रेण अण् प्रत्यये कृते सति सांख्यम् इति पदस्य निष्पत्तिः जायते।
अत्र भवन्तः पश्यन्तु सांख्यमिति पदं कथं निष्पद्यते। संख्या शब्दः अण् प्रत्ययः, संख्या अण् सांख्यम् इति। क्लियर? अस्तु, पुनः अग्रे वयं जानीमः। अत्र पुनः भवन्तः पश्यन्तु सम्यक् ख्यायते प्रकाश्यते वस्तुतत्त्वम् अनया इति संख्या। संख्या नाम किं? सम्यक् ख्यायते प्रकाश्यते वस्तुतत्त्वम् अनया इति संख्या। अतः संख्या नाम किं? संख्या नाम सम्यक् ज्ञानम्। सा अस्ति यत्र तत् सांख्यम्। सा अस्ति नाम संख्या अस्ति यत्र तत् सांख्यम्। अर्थात यत्र सम्यक् ज्ञानं भवति। कस्य सम्यक् ज्ञानं? कस्मिन् विषये सम्यक् ज्ञानं? वस्तुतत्त्वस्य विषये। वस्तुतत्त्वविषये, परमतत्त्वविषये यत्र सम्यक् ज्ञानं जायते तद्भवति सांख्यम्। अवगतम्? ओके। पुनश्च अत्र उक्तं वर्तते संख्या प्रकुर्वते चैव प्रकृतिं च प्रचक्ष्यते तत्त्वानि च चतुर्विंशत् सांख्यमिति प्रकीर्तितम्। सांख्यमिति प्रकीर्तितम्। किं जायते अत्र? संख्या प्रकुर्वते, अत्र गणना क्रियते। केषां गणना क्रियते? तत्त्वानां गणना क्रियते। अत्र भवन्तः पश्यन्तु तत्त्वानि च चतुर्विंशत्। अस्मिन् श्लोके चतुर्विंशति संख्याकानां तत्त्वानाम् उल्लेखः अस्ति। सांख्यदर्शनं पंचविंशति तत्त्वानां गणनां करोति। पंचविंशति संख्याकानि तत्त्वानि वर्णयति। कति तत्त्वानि? पंचविंशति संख्याकानि तत्त्वानि। अतः तत्त्वानां गणनात्वात् एतत् दर्शनं सांख्यदर्शनम् इति प्रकीर्तितं वर्तते। क्लियर? साधु, बहु शोभनम्। पुनः अग्रे गच्छामः। अत्र सांख्यदर्शनस्य विशेषतः वा प्रतिपाद्यविषयः। सांख्यदर्शने केषां विषयाणां वर्णनं वर्तते? अत्र भवन्तः पश्यन्तु त्रिविधानां दुःखानां वर्णनं, बन्धमोक्षयोः विचाराश्च। त्रिविधं दुःखं किं? प्रथमकारिकायां सांख्यकारिकायाम् उक्तं दुःखत्रयाभिघाता जिज्ञासा इत्यादि रूपेण आध्यात्मिकम्, आधिभौतिकम्, आधिदैविकम् इति त्रिविधं दुःखम्। एतानि दुःखानि वर्णयति। एवमेव सांख्यदर्शनं वदति यत् पंचविंशति तत्त्वानां ज्ञानेन दुःखानि निवृत्तानि भविष्यन्ति, दुःखानि दूरीभूतानि भविष्यन्ति। यदा दुःखानि दूरीभूतानि भविष्यन्ति तदानीं मानवः मोक्षं प्राप्नोति, कैवल्यं प्राप्नोति इति सांख्यदर्शनस्य अभिप्रायः। एवमेव वयम् अत्र पश्यामः पंचविंशति तत्त्वानां ज्ञानं कारयति। पंचविंशति संख्याकानि तत्त्वानि कानि वर्तन्ते अग्रे वयं जानीमः। तथैव गुणस्वरूप विवेचनं, गुणान् विवेचयति। त्रयो गुणाः वर्तन्ते, सत्त्वगुणः, रजोगुणः, तमगुणः इति। एतेषां गुणानां स्वरूपं वर्णयति सांख्यदर्शनम्। पुनश्च सत्कार्यवादस्य सिद्धान्तः सांख्यदर्शने प्रमुखः सिद्धान्तः वर्तते।
अस्मिन् सिद्धांत विषये वर्णयति सांख्यदर्शनम्। पुनश्च जगतः उत्पत्ति विषयक ज्ञानम्, अर्थात सृष्टिक्रमः, सृष्टिः कथं संजाता, सृष्टेः कश्चन क्रमः वर्तते, सांख्यदर्शनम् अमुं क्रमम् अपि वर्णयति। पुनश्च अग्रे जानीमः जगतः विकास प्रक्रियायाः ज्ञानं, जगतः विकासः कथं जायते एतदपि वर्णयति। पुनश्च ज्ञान अज्ञानयोः स्वरूप विवेचनम्, ज्ञान अज्ञानयोः स्वरूपम् अग्रे वयं जानीमः विस्तृतरूपेण। पुनश्च वयमत्र पश्यामः अनेकात्मवाद पुरुषस्य संस्थापनम्। सांख्यदर्शनं पुरुषबहुत्वं वर्णयति, पुरुषबहुत्वस्य सिद्धिं करोति इति अग्रे जानीमः। तथैव मुख्य विषयः प्रमाण विचारः। विविधानां प्रमाणानां माध्यमेन तत्त्वं विचारयति सांख्यदर्शनम्। सांख्यदर्शने कति प्रमाणानि वर्तन्ते? सांख्यदर्शने त्रीणि प्रमाणानि। दृष्टमनुमानमाप्तवचनं च सर्वप्रमाणसिद्धत्वात् इति सांख्यकारिकायां वर्तते। अत्र पश्यन्तु प्रत्यक्ष प्रमाणम्, अनुमान प्रमाणम्, शब्द प्रमाणं च। एतेषां प्रमाणानाम् आश्रयेण सांख्यदर्शनं तत्त्वानि वर्णयति। एते सर्वे विषयाः सांख्यदर्शने प्रकीर्तिताः वर्तन्ते। एतान् विषयान् अतिरिच्य अन्येपि बहवः विषयाः वर्णिताः। प्रसिद्धाः सांख्याचार्याः, सांख्यदर्शनस्य भाष्यकारः, तेषां भाष्यग्रन्थेषु तत्त्वानि वर्णयन्ति। तर्हि अग्रिमकक्षायाम्, अग्रिमेषु दिनेषु वयम् इतोपि सांख्यदर्शनम् आश्रित्य एतेषां सर्वेषां विषयाणां सन्दर्भे विस्तृतरूपेण ज्ञानं प्राप्नुमः। तर्हि अद्य वयम् अत्रैव भवामः। पुनः अग्रिमकक्षायाम् अत्रैव यूट्यूब पटले वयं सर्वे समवेताः भविष्यामः। तावत्पर्यन्तं भवद्भ्यः सर्वेभ्यः धन्यवादः। नमो नमः। पुनर्मिलामः।